attack without. Samskarasya sukham, samskarasya dukham, ata sarvatrapi, samskarasya vikasaha, samskarasya avirudhi, ata sarvatrapi, mama sambandha avasa. यदि एका संस्कृतं निंदति तर्हि किं भवेत् मम को भावे हे अयं संस्कृतं निंदति मूर्खा न जानाति इति भावः भवति यदि संस्कृतस्य प्रशंसां कस्य करोति मम आनन्दः भवति संस्कृतं पठित्वा कश्चित् किमपि पारितोषकं प्राप्तवान् ह मम भ्राता पारितोषकं प्राप्तवान् इति आनन्दः भवेत् संस्कृतविद्यालये छात्राः अधिकाः जाताः आनन्दः भवेत् ऐसा विद्यालय कश्चन अस्ति छात्रा गच्छन्ति आगच्छन्ति एवं न तत्र छात्र संख्या यदि अधिका भवति मम आनन्दः यदि छात्रा न सन्ति मम दुःखम् एवं संस्कृतसम्बन्धः अस्माकं यावत् भवति तावत् सा भाषा अस्माकं भवति संस्कृतस्य मुख्या समस्या अत्र अस्ति संस्कृतं कस्मिन्नपि राज्ये नास्ति यथा कन्नड भाषा कुत्र अस्ति कर्नाटक राज्ये अस्ति एका भूमि अस्ति तस्मात् अत्र ये जन्म प्राप्नुवन्ति ते सर्वे मम भाषा इति वदन्ति अद्यत्वे सर्वे आङ्ग्लभाषया वदन्तः सन्ति तथापि अहं कर्नाटके जातः अतः कन्नडं मम भाषा इति केचन अत्र ये जातः ते चिन्तयन्ति तमिळ्नाडु अस्ति तमिळ्जनाः सर्वे किं चिन्तयन्ति तमिळ्नाडु मध्ये ये जन्म प्राप्ते सर्वे वदन्ति अस्माकं भाषा इति एवं संस्कृतस्य भूमिः कुत्र अस्ति तमिळ्नाडु अस्ति कर्नाटकम् अस्ति आन्ध्रप्रदेशः अस्ति मध्यप्रदेशः अस्ति उत्तरप्रदेशः अस्ति संस्कृतप्रदेशः कुत्रापि नास्ति तर्हि भाषायाः निमित्तं भाषायाः रक्षणार्थम् एक आधार बेस् आवश्यकं भूमिः इति वयं वदामः यथा अस्माकं गृहं भवति अस्माकम् आधारः तथा भाषायाः एकः आधारः संस्कृतस्य भूमिः नास्ति अतः संस्कृतं समग्रदेशे अस्ति किन्तु कीदृशः स्थितो अस्ति त्रिशङ्कु स्थितो आधारमस्ति यदि वस्तु किमपि आवश्यकम् एतद् अस्ति आधारं विना यदि पतति तावदेव एवञ्च संस्कृतं कुत्र अस्ति इदानीम् आधारं विना एव लभ्यते तत्र तर्हि एतस्य स्थिरता कल्पनीया किं करणीयम् संस्कृतस्य अटैच्मेंट वर्धनीय संबंधः वर्धनीय यतो अन्य आधारः नास्ति अस्माकं भूमिः नास्ति एका विशेष भूमिः नास्ति अथवा संस्कृतस्य भाषितारः सन्ति वा ते न्यूनाः यथा कर्नाटके सन्ति तुळु कोङ्कणि इत्यादि भाषाः सन्ति अन्येपि सन्ति तादृशभाषाणां कोडवैति भाषा अस्ति तासां भाषाणां रक्षणं के कुर्वन्ति तया भाषया ये सम्भाषणं कुर्वन्ति के कुर्वन्ति अतः भूमिः नास्ति चेत् सेकेण्ड् आप्शन् किं भवेत् अस्माकं भाषितारः अपेक्षितः अतः प्रथमं तु आधारः भूमिः अथवा द्वितीयः विकल्पः कः आवश्यकः भाषितारः यदि अस्ति तर्हि भाषां वयं रक्षितुं शक्नुमः संस्कृतस्य न भूमिः संस्कृतस्य भाषितारः अपि कुत्र सन्ति इति कदाचित् नीत्वा एवम् अन्वेष्टव्यं फेशन् रूपेण अतः एका नूतना भाषा अस्ति इति कारणतः यदा इच्छामि तदा सम्भाषणकर्तारः तत्र तु लभ्यन्ते अद्यत्वे तदर्थमेव कार्यं प्रचलति अतः सम्भाषणकर्तारः किञ्चित् अधिकतया सन्ति किन्तु यथा कन्नडभाषां सर्वदा कन्नडभाषया सर्वदा वदन्ति यथा तमिळ्भाषया वदन्ति यथा तेलुगुभाषया वदन्ति तथा भाषितारः सन्ति वा ते वस्तुतः भाषितारः इत्यस्य अर्थः सः वयं सर्वे सम्भाषणं कुर्मः वस्तुतः वयं भाषितारः न भाषितारः भवितुम् इच्छामः अतः गौणप्रयोगः इति वयं वदामः मुख्यप्रयोगः गौणप्रयोगेन भाषितारः यथा मम सुहृत् अस्ति मम भ्राता एव सः वस्तुतः भ्राता तर्हि अयं मम भ्राता इति वदामि यतः मम सम्बन्धः तथा अस्ति तस्मात् अयं मम भ्राता इति वदामि किन्तु सः मम औरसः न तथापि गौणप्रयोगः तद्वत् वयं सर्वे भाषितारः इति वक्तुं शक्नुमः किन्तु वस्तुतः भाषितारः भवितुमिच्छामः भवितव्यं यदि
भवति तर्हि एतस्याः भाषायाः रक्षणकर्तारः के इति प्रश्नस्य उत्तरं न भवति एषः प्रश्नः संस्कृतभाषायां महाकारक महाकारक एतस्य उत्तरं वयं प्राप्तुं न शक्तवन्तः तस्मात् एतस्याः भाषायाः ह्रासः वयं कालिदासभाषा इति बहु नामानि वदामः किन्तु तदानीं या स्थितिः आसीत् इदानीं या स्थितिः अस्ति तयोः तोरणं यदि कुर्मः एकः पर्वतः अपरः परमाणु इदानीं संस्कृतमस्ति किन्तु पर्वतः अन्यः परमाणुः अन्यः पूर्वं संस्कृतं पूर्वं नाम कदा संस्कृतं व्यवहारभाषा आसीत् वा न वा आसीत् कदा आसीत् कालिदासकाले आसीत् वा तदानीं क्षीणदशा आसीत् इति चिन्तयामः किञ्चित् किञ्चित् आसीत् किन्तु व्यापकरूपेण नास्ति प्रायः बहु प्राचीनकाले चिन्तयामि अत्र अस्मिन् देशे संस्कृतम् एकमेव कदा इति सामान्यतः ऊहां कुर्मः अस्माकं भारतीयभाषाणाम् इतिहासः अत्यधिक इतिहास प्राचीनभाषाः काश्चन सन्ति यथा इदानीं कन्नडभाषा किञ्चित् प्राचीना तेलुगुभाषा प्राचीना तमिळुभाषा प्राचीना द्वित्राः भाषाः प्राचीनाः सन्ति एतेषाम् एतासाम् इतिहासः कियदस्ति द्विसहस्रं वर्षाणि अस्तु पुनः पञ्चशतं स्वीकरोतु 2500 स्वीकरोतु इतोपि पञ्चशतं ग्रेस् ददाति 3000 इति स्वीकरोतु 3000 पूर्वं अस्यां भारतभूमौ का भाषा आसीत् इङ्ग्लिश् आसीत् वा अथवा फ्रेञ्च् आसीत् वा जर्मन् आसीत् वा नास्ति यदि स्यात् त्रिसहस्रवर्षेभ्यः पूर्वं चतुस्सहस्रवर्षेभ्यः पूर्वं यदि स्यात् तर्हि का भाषा संस्कृतभाषा एव तस्मिन् काले तदा यदा अन्याः भाषाः न उत्पन्नाः तस्मिन् काले प्रायः संस्कृतं व्यवहारपथे आसीत् पाणिनिः इत्यादयः यदा यस्मिन् काले अजीवन् तस्मिन् काले तत्रापि किञ्चित् ह्रासः जातः स्यात् किन्तु तादृशकाल संस्कृतस्य इतिहासस्तु प्रायः 10,000 पूर्वम् अस्माभिः चिन्तनीयम् आरम्भं वयं ज्ञातुं न शक्नुमः कदा अभवत् इति 10,000 इतिहासस्तु अवश्यम् अस्ति यद् आधुनिकाः अपि अङ्गीकुर्वन्ति अस्माकं तु परम्परा अस्ति बहु विस्तृतं वयं तु मन्वन्तरगणनां कुर्मः परञ्च तत्र वस्तुस्थितिः अपि अस्ति इदानीमपि सन्ध्यावन्दनादिकं ये कुर्वन्ति सङ्कल्पः करणीयः सङ्कल्पकरणसमये वयं सर्वं देशकालादिसङ्कीर्तनं कृत्वा एकैकदिनमपि गणयामः तत्र अस्मिन् कलियुगः अस्मिन् कलियुगम् अस्मिन् दिने आरब्धं ततः एवमिति इदानीमेव वदामः एषः संवत्सरः एषः मासः एषमिति सर्वं वदामः एवञ्च प्रतिदिनं वयं वदन्तः स्मः तत् कदा इदानीम् आरब्धं वा इदानीं न एवं पितामहः प्रपितामहः इति ते एवं प्राचीनाः ये आसन् विशिष्य अस्माकं ऋषयः भवन्ति स्म गोत्रऋषयः तेपि एतदेव उक्तवन्तः तेषां पूर्वजापि एतदेव उक्तवन्तः स्युः एवं ततः आरभ्य प्रतिदिनं वयं वदन्तः आगतवन्तः एकस्मिन् दिने अपि प्रस्तुतिर्नास्ति एवञ्च एकैकं दिनं गणितवन्तः स्मः एकैकं दिनम् उक्तवन्तः स्मः यथा सोमवासरः मङ्गलवासरः बुधवासरः गुरुवासरः ब्रह्मदिनाङ्कः द्वितीयदिनाङ्कः इति वदामः तद्वदेव ये सन्ध्यावन्दनादिकं कुर्वन्ति ते वदन्ते एव आगतवन्तः तत् तस्मात् कालादपि वयं वदन्तः स्मः किन्तु विदेशीयाः अस्मान् वदन्ति तेषाम् इतिहासप्रज्ञा नास्ति तेषाम् इतिहासः अन्यः एषा अस्माकम् इतिहासः किन्तु मम ऋषिः इदानीं मम अस्ति आङ्गीयसः इति कश्चन ऋषिः आसीत् इति सः उक्तवान् इति किं प्रमाणम् आं तावदेव श्रद्धा एव सः मम पूर्वजः इति तस्य प्रमाणं नास्ति इदानीं डि एन् ए इत्यादि परीक्षां कर्तुं न शक्नुमः किन्तु सः मम पूर्वजः एव तस्य किं पितामहः यः अस्ति सः मम पितामहः इति कथम् अहम् अङ्गीकरोमि मम पितामहः मातापितरौ उक्तवन्तः तस्मात् अयं मम पितामहः इति वदामि अधीतापि स्यात् किन्तु श्रद्धा यदा मम मातापितरौ असत्यं न वदतः सर्वेण कथा पितामहः प्रपितामहः इति वदामि एवं ते ऋषयः ये आसन् तेपि यदेव उक्तवन्तः यथा सा एव परम्परा अस्माकम् अस्ति इदानीं
एवं वक्तव्यमिति के अस्मान् बोधितवन्तः तेव तर्हि ततः आरभ्य वयं वदन्तः स्म एवं संस्कृतभाषायाः बहु प्राचीनता अस्ति तस्मिन् काले सर्वत्र समग्रदेशे व्यवहारे आसीत् किन्तु इदानीं कुत्र व्यवहारे अस्ति एकस्मिन् अपि गृहे प्रायः नास्ति इदानीं भाषा का अस्ति विभिन्नाः भारतीयभाषाः सन्ति तर कन्नडम् अस्ति तेलुगु अस्ति तमिळ् अस्ति हिन्दी अस्ति गुजराती अस्ति मराठी अस्ति सर्वाः भाषाः सन्ति संस्कृतं नास्ति या भाषा सर्वत्र आसीत् सा इदानीं कुत्रापि नास्ति एतस्य द्वारा वयं किञ्चित् ऊहां कर्तुं शक्नुमः पर्वतः कीदृशः आसीत् परमाणुः कीदृशः अस्ति तन्नाम अस्माकं सर्वेषां गृहे पूर्वजानां काले प्रपितामहः इत्यादि बहु प्राचीनकाले अस्माकं गृहे अपि संस्कृतम् आसीत् इदानीम् अहं वदामि भवन्तः सन्ति मम गृहे तमिळ्भाषा अस्ति तमिळ्भाषा अस्ति सा भाषा अस्ति एषा भाषा संस्कृतं नासीत् इति वयम् ऊहां कर्तुं न शक्नुमः किन्तु वस्तुतः आसीत् क्रमेण सा भाषा लुप्ता किमर्थं लुप्ता एतदेव कारणं भूमिर्नास्ति भाषिकाराणि न सन्ति भाषारक्षणार्थं मुख्यं स्थलं एतदेव अस्माकं बेङ्गलूरुनगरे कन्नडम् अल्पसङ्ख्याकभाषा नाम यद्यपि राजधानी इति वदामः 20% विंशति प्रतिशतं जनाः कन्नडभाषाभाषिणः सन्ति अन्ये सर्वे अन्यभाषाभाषिणः यतः इदं तु सीमाप्रदेशे अस्ति तमिळ्जनाः सन्ति तेलुगु सन्ति मलयाळं सन्ति गुजराती सन्ति मराठी सर्वे जनाः अत्र सन्ति एतत्तु एकं महानगरम् इति कारणतः सर्वे आगताः सन्ति ते सर्वे कतिभ्यः वर्षेभ्यः अस्मिन् नगरे सन्ति शतं द्विशतं त्रिशतं वर्षाणि एव तत्र जीवितवन्तः इति सन्ति तेषां गृहे का भाषा अस्ति तेषां भाषा कन्नडं ते जानन्ति केचन नूतनः न जानन्ति किन्तु शताधिकवर्षेभ्यः ये अत्र वासं कृतवन्तः तेषां गृहे का भाषा अस्ति तेषां मातृभाषा अत्र अस्ति सा कथं जीवति कथं जीवति यतः ते तया भाषया उक्तवन्तः मातापितरौ उक्तवन्तः पुत्रान् बोधितवन्तः पुत्रः प्रौढ अभवत् स्वपुत्रान् उक्तवान् एवं परम्परया तां भाषां रक्षितवन्तः यदि एकस्यां परम्परायाम् एवं पाठं न जातं तर्हि किं भवति तस्मात् गृहात् सा भाषा अवगता भवति नेक्स्ट् जनरेशन् सा भाषा नास्ति तदनन्तर जनरेशन् 100% एव पूर्वतः अवगता एव तर्हि भाषा रक्षणीया चेत् किं करणीयं सम्भाषणं करणीयम् एतत् भाषायाः दृष्ट्या बहु मुख्यम् अहं गृहस्य उदाहरणम् आदौ स्वीकृतवान् अटेच्मेण्ट् इति उक्तवान् सम्बन्धः सम्भाषणद्वारा वयं भाषायाः सम्बन्धं रक्षितुं शक्नुमः आदौ कृत्रिमरूपेण भवति यथा वयम् इदानीं सर्वे कुर्वन्तः स्मः इदं तु नेशनल् न अस्ति अस्माकं निर्णयम् अङ्गीकरोति इदम् अहं प्रयासं कुर्वन्नस्मि संस्कृतेन वक्तुं शक्नोमि वदामि किन्तु तथापि मम तथा तृप्तिर्नास्ति इति वयं तदेव वयं कृत्रिमस्तरे स्मः क्रमेण एषा सहजस्थितिरूपेण अद्यत्वे संस्कृतभारती कारणतः बहुषु गृहेषु संस्कृतं सहजभाषा अस्ति सहजभाषा इत्यस्य अस्माकम् अर्थः तात्पर्यं किं यया भाषया शिशुः जगत् पश्यति सा सहजा भाषा इति वदामः वयं सर्वे कया भाषया एतत् जगत् दृष्टवन्तः कन्नडभाषया तमिळभाषया हिन्दी भिन्नभिन्नभाषाभ्यः वयं जगत् दृष्टवन्तः सहजस्थितिः नाम का एतत् जगत् एतस्य जगतः परिचयः संस्कृतद्वारा भवेत् एषा भित्तिः एषा दीपः एषा एतद् वातायनम् इति एवम् एषा पिता एषा माता इति एतत् सर्वस्य परिचयः संस्कृतद्वारा यदि भवति तर्हि सा सहजस्थितिः गच्छता कालेन तां स्थितिं यदि प्राप्तुं शक्नुयाम एषा स्थितिः यदि विकसिता भवति तर्हि संस्कृतभाषा रक्षिता भवति इदे स्कूल् मध्ये कालेज् मध्ये तत्सर्वं छात्राः गच्छन्ति आगच्छन्ति एषा स्थितिरस्ति किल तत्तु भोजनादिनिमित्तं भगिनी अध्यापिका अस्ति
तेन किं भवति केचन छात्राः पठन्ति तस्य एकः उद्योगः अस्ति अस्थिरः भवतु एतादृशानां केषां उद्योगस्थिरता भवति इति विहाय स्कूल् कालेजस् मध्ये संस्कृतम् अस्ति अथवा अधिकं भवति चेत् किं भवेत् अतः सर्वत्र सर्वविद्यालयेषु संस्कृतम् अस्ति तर्हि किं भवति अस्माकम् उद्योगावसराः अधिकाः भवन्ति तद्विहाय संस्कृतभाषारक्षणं सर्वथा न ते छात्राः परीक्षापर्यन्तं पठन्ति परीक्षानन्तरं त्यक्त्वा अन्यत्र गतवन्तः एवं विद्यालयादिषु अद्य संस्कृतस्य आधारः तादृश एक आधारः अस्माभिः चिन्तितः अस्ति विद्यालयेषु कर्णाटकसर्वकारः सर्वेषु विद्यालयेषु प्रथमभाषारूपेण करोतु अस्माकम् आनन्दः भविष्यति भाषारक्षणं भविष्यति इति वयं चिन्तयामः एषः वस्तुतः कन्नडभाषा एकम् अस्ति मार्जारस्य शिरसि स्थापितः दीप एव मूषकः यावत् नायाति तावत् दीपः तिष्ठति मूषकः आगतश्चेत् दीपः पत्यते एवं भाषायाः रक्षणार्थं वयं तादृशमेकम् आधारं चिन्तयन्तः स्मः स्कूल् कालेज् मध्ये सर्वत्र संस्कृतं भवतु प्रैमरि लेवल् मध्ये भवतु मिडल् स्कूल् सर्वत्र संस्कृतम् इति भवतु भाषायाः रक्षणं भविष्यति अथवा ग्रन्थप्रकाशनं भवतु भाषायाः रक्षणं भविष्यति एतेन केवलम् उदरस्य पोषणं भविष्यति भाषायाः रक्षणं न भविष्यति भाषायाः रक्षणं तर्हि किं कुतः भवेत् वयं यत् कुर्वन्तः स्मः सम्भाषणं यत् कुर्वन्तः स्मः इतः भवितुमर्हति अतः मुख्यतया वयं तद्निवेदयं सम्भाषणं करोमि सामान्यसम्भाषणं गच्छामि आगच्छामि च सम्भाषणम् इदानीं तु किञ्चित् फेशन् रूपेण कदाचित् वदन्तः स्मः अथवा यदा शक्यते यदा सहमति वदामः संस्कृतेन अपि वदामः एतत् अपि शब्दस्य स्थाने एव शब्दः आदौ स्थापनीयः तदानीमपि कृत्रिमता एव अस्ति तथापि प्रथमस्तरः संस्कृतेन अपि संस्कृतेन सम्भाषणं संस्कृतेन अपि सम्भाषणं संस्कृतेन एव सम्भाषणम् इति क्रमेण गन्तव्यं तथा यदि वयं कुर्मः तर्हि संस्कृतम् अस्माकं भाषा मम भाषा भविष्यति इदानीं वस्तुतः संस्कृतम् अस्माकं भाषा अस्ति वा अभिमानेन वदामि तदन्यत् किन्तु सम्बन्धं यदि पश्यामः न संस्कृतम् अस्माकं भाषा इति वक्तुं मनः नाङ्गीकरोति अन्तरङ्गे न दोषः अस्ति अहं बहूनि वर्षाणि कार्यं कुर्वन् अस्मि मम अन्तरङ्गमपि किं वदति संस्कृतं मम भाषा इति कथमपि स्मारयति भवतः भाषा न कुत्रापि दोषः अस्ति रन्ध्रं दृश्यते इति स्मारयति मनः तदा तादृशसंस्कारः आवश्यकः गच्छता कारणं तद् भवति तस्मात् सामान्यसम्भाषणम् एतदर्थं पाण्डित्यं नावश्यकम् कन्नडभाषया ये वदन्ति ते सर्वे महामहाविद्वांसाः वा न ग्रामीणाः ये भवन्ति नामलेखनमपि ते न जानन्ति ते कन्नडभाषाभाषिणो वा न वा अस्मदीया वा न वा तन्न जानाति एवञ्च सम्भाषणस्य भाषारक्षणस्य च अध्ययनस्य च कोऽपि मन्दः यदि सम्भाषणं कुर्वन्ति अथवा लेखितुं शक्यते सन्तोषः किन्तु भाषारक्षणार्थं तत्सर्वम् अनिवार्यं न अतः व्याकरणं पठनीयं वा यदि इच्छन्ति पठन्तु यदि न इच्छन्ति मा पठन्तु का व्यवहारं नास्ति किन्तु किं करणीयं सम्भाषणं करणीयं मम भाषा भवेत् तदा किञ्चित् आत्मविश्वासपूर्वकम् एषा मम भाषा इति वक्तुं धैर्यं नैतिकं धैर्यम् अद्यत्वे उपदेशः बहुधा प्रचलति तस्य निमित्तं नैतिकं धैर्यं न भवता चौर्यं न करणीयं भवता धूमपानं न करणीयं भवता तथा करणीयम् इति कर्मणि प्रयोगं बहुधा कर्तुं शक्नोमि मया आचरणीयम् इति अत्यत्र नियमः नास्ति किन्तु प्राचीनकाले एवमासीत् वा कोऽपि गुरुः अथवा कोऽपि विद्वान् कोऽपि पण्डितः एवं न वदति स्म स्वयम् आचरणं कृत्वा अनन्तरं हा भवता करणीयं न करणीयम् इति रामकृष्णपरमहंसस्य कथा अस्ति किल कश्चन बालः गुडं खादति स्म माता आनीतवती गुडं खादति इति एषा श्वः आगच्छतु अग्रे सप्ताहे आगच्छतु मासानन्तरम् आगच्छतु इति उक्तवान् अन्ते एकस्मिन् उक्तवान् गुडः न खादनीयः इति किमर्थम् एतद् वचनमेव मासपूर्वमेव वक्तुं शक्यमासीत् किल एवं श्वः आगच्छतु परश्वः आगच्छतु मासानन्तरम् इति किमर्थम् उक्तवान् सा माता पृष्टवती सा उक्तवान् अहमपि गुडं खादामि स्म यावत् स्वयं गुडं खादति स्म तावत् गुडं मा खाद इति वक्तुं नैतिकाधिकारः नास्ति इति रामकृष्णपरमहंसः चिन्तयति
सति इतिहास पुराण प्राचीन पुरुषाण अस्माक सर्वेशा काल अस्ट काले चिंतता सी प्राचीन काले तो सर्वदा तथा खिल आचरण विना प्राय कोपि न उपदिशत अद्य उपदेशों वृत्ति अतः उपदेश बहुधा कर्म शक्ति किं करें दीर्घावली मम शक्ति अस्त कि मैं किं करें भिन्न प्रश्न भवन कौती न वक्त एवं आचरण से उपदेश अद्य महान भेद अतः संस्कृत संभाषण करनीय उपदेश आचरण एक आचरण यदिम भाषा रक्षित शक्य देशे यदि एक आचरण न्यूनमस्त तरी संस्कृत विकास न्यून भवती वर्षा वयमेत आचरण से भाषा संबंध न कल संभाषण न कृतवत एवं पर्वतस्थित आसत परमाणुस्थित परमाणु प्राप्त दुख नुभवाम यदि संस्कृत सह भगवता रक्षिष्य स्वयं स्थास्यति यावत्स्थास्यन्ति गिरयः यावच्चन्द्रो दिवाकरौ एषा भाषा स्थास्यति इति वयं भगवते सर्वं कॉन्ट्राक्ट दत्तवन्तः भाषा रक्षणकार्यं कस्य भगवतः इति किन्तु भगवान् अपि किं वदति भवतः प्रयत्नः अस्ति वा मम आशीर्वादः अस्ति भवतः प्रयत्नः नास्ति मम आशीर्वादः च नास्ति भगवता एव सर्वदा तदेव अस्माकं प्रयत्नः अस्ति वा आशीर्वादः अस्ति अतः भगवान् स्वयम् आगत्य अस्मान् गृहस्य स्वच्छतां न करोति अस्माकं गृहस्य स्वच्छता अस्माकं गृहस्य वृद्धिः अस्माभिः करणीया भगवता आशीर्वादः अस्ति यदि प्रयत्नः अस्ति तर्हि यदि वयं सुखेन स्वभिमः वयं शरणं न कुर्मः तर्हि भगवान् भवते किं करोति विद्यमानं स्वीकृत्य गच्छामि इति वदति एवं च भगवता आशीर्वादः कुत्र अस्ति यत्र प्रयासः तत्र अतः एतां भाषां न भगवान् रक्षिष्यते एषा स्वयमेव रक्षिता भविष्यति सर्वथा न वयं संस्कृतज्ञाः संस्कृतभिमानिनः कियता श्रमेण कार्यं कुर्याम तदवलम्ब्य एतस्याः भाषायां भविष्यम् अस्ति अद्यत्वे एषा भावा देशे सर्वत्र व्यापकः अस्ति तस्मात् किञ्चित् आशा अस्ति सर्वेषा भाषा रक्षिता भवितुमर्हति इति इदानीं तु वयं स्मः अस्माकम् अनन्तरकाले पुत्रपौत्रादयः भविष्यन्ति ते तु संस्कृतमिच्छन्ति एव यथा वयम् इच्छामः तथैव ते अस्मान् प्रक्षयन्ति यदा वयं वृद्धाः भवामः ते अस्मान् प्रक्षयन्ति भवन्तः एतस्याः भाषायाः रक्षणार्थं किं कृतवन्तः इति न भोः अहं तु कम्प्यूटर् तन्त्रज्ञः आसम् अहं तादृशः आसम् एवं कार्यं कृतवान् गृहिणी अहम् एवं सर्वं बहु कार्यं व्यग्रतः आसीत् किमपि कर्तुं न शक्तमेव तर्हि सः पौत्रः अस्ति सः कर्तयिष्यति एषा एका विशिष्टा भाषा एतस्याः रक्षणार्थं भवता किमपि न कृतम् अतः भवता पापमाचरितं सः वदति वा न किन्तु वस्तुस्थितिः एषा एवञ्च एषा अस्माभिः किं करणीयम् एतस्याः भाषायाः रक्षणं कृत्वा अग्रे दापयेत् इतोपि उत्तमं कृत्वा इदानीम् एकम् अस्ति इतोपि उत्तमं कृत्वा अग्रे दातव्यं तेपि इतोपि उत्तमं कृत्वा अग्रे दास्यन्ति इदानीं विकासः भवति इदानीम् अस्माकं यदस्ति तस्य रक्षणमपि कष्टाय अस्ति तत्र मध्ये मध्ये रन्ध्राणि अपि सन्ति कीटानि सन्ति तेषाम् अवसारणं वयं न कुर्मः तर्हि पुत्रपौत्रादयः किं वदिष्यन्ति हे भवता सम्यक् कार्यं न कृतं कर्तव्यं न कृतम् इति वदिष्यन्ति अतः आदौ अस्माभिः किं करणीयं स्वकर्तव्यं मम कर्तव्यं किम् एतस्याः भाषायाः रक्षणं यदि शक्यते किञ्चित् अधिकं विकासं कल्पयामि किञ्चित् सौन्दर्यं कल्पयामि एतत् कृत्वा अनन्तरजनानां कृते अन्नदानं मम कार्यं समाप्तम् अनन्तरं एतस्य रक्षणं के करिष्यन्ति अग्रे अन्ये करिष्यन्ति इदानीम् अस्माकम् हस्ते यद् आगतम् एतत् कीटभक्षितमस्ति कारणं किं पूर्वजाः ये आसन् ते कार्यं न कृतवन्तः तेषां निन्दनं तैः किं करणीयम् आसीत् अस्माभिः चिन्तनीयं नास्ति तदर्थं वयम् अस्मान् भगवान् न सृष्टवान् अतः मम पिता पितामहः किं कृतवान् तेन पापमाचरितं तस्य जज्मेण्ट् कर्तुं भगवान् अस्मान् न प्रेषितवान् अस्मान् किमर्थं प्रेषितवान् भवता भवत्या च कार्यं करणीयमिति निमित्तं भगवान् अस्मान् सृष्टवान् एवं सर्वं धनम् आनुकूल्यं सर्वं किमर्थं भगवान् कल्पितवान् किं कार्यं करोतु एवं गृहं स्यात् संस्कृतिः स्यात् संस्कारः भाषा स्यात् एतत् सर्वस्य रक्षणं करोतु इति निमित्तम् अस्माकं निमित्तं भगवान् धनं दत्तवान् अद्यत्वे तु भगवान्
हस्तद्वयेनापि धनं ददाति। मम पिता यदा आसीत् तस्मिन् काले प्रायः गृहनिर्माणं कदा भवति स्म, उद्योगिनः ये भवन्ति स्म, रिटैर्मेण्ट् अनन्तरम्, इदानीं गृहनिर्माणं कदा भवति, अपायण्ट्मेण्ट् समनन्तरमेव, भवान् स्वीक्रियते, पञ्चवर्षाभ्यन्तरे एकं महत् गृहं निर्मितं भवति। भगवान् अस्माकं कियत् दत्तवान् पश्यतु, आनुकूल्यं कालः परिवर्तते, एतत् दोषः इति अहं न वदामि, किन्तु भगवता एतत् दत्तम्। एकं जीवनसूत्रमस्ति अस्माकं, मम एकः कश्चन प्रसिद्धः, भवन्तः अपि नाम श्रुतवन्तः, लेखकः अस्ति कन्नडभाषायां, शिवरामकारन्तः इति, किञ्चित् मूर्खता अस्ति तस्य, तदा सः तु धनं न सम्पादयितुं बहु न उद्युक्तः, अतः समाजविकासार्थं तस्य एकं जीवनसूत्रमस्ति, संस्कृतेव प्रसिद्धं, जीवने यावत् आधारं स्यात् प्रदानं ततोऽधिकं, सः तत् वदति। यदा अस्माकं जीवनं समाप्तं भवति, चित्रगुप्तः इति कश्चन अस्ति, तस्य समीपे अस्माकं सर्व अकौण्ट् अस्ति, गणना अस्ति एव, सः उद्घाट्य पश्यति भवता जीवने कियत् प्राप्तं, भवता जीवने कियत् दत्तम् इति, यावत् प्राप्तं ततोपि किञ्चित् वा अधिकं दातव्यं किल, नो चेत् इदं किम् इदं भवति वाणिज्यम् इति किल, कश्चन 1% वा लाभः भवेत् किल, 60% व्ययः कृतः, 40% इन्कम् अस्ति चेत् बुद्धिमत्ता नास्ति। एवञ्च जीवनेपि यावत् प्राप्तं ततोपि किञ्चित् वा अधिकं दातव्यं किल, तथापि सर्वेषां जीवनस्ति एतदेव सूत्रमस्ति। अतः अहं वदामि संस्कृताय यच्छन्तु, जीवने भगवता बहु कल्पित दत्तमस्ति, सर्वस्य उपभोगः स्वीकृतः, अस्तु सन्तोषः, किन्तु दानमपि कर्तव्यम्, एतत्तु जीवनसूत्रम्। अतः विशिष्य भाषादृष्ट्या वदामि, संस्कृतेन सम्भाषणं करणीयम् इति एकः अर्थः। द्वितीया, मम तु मुख्यः, अहं तु बिज़नेस् निमित्तम् अत्र आगतवान्, मम बिज़नेस् किमिति सः उक्तवान् किञ्चित् संक्षेपेण, अहं किं निमित्तम् अत्र आगतवान्, भवन्तः सर्वे सम्भाषणं कुर्वन्ति कुर्वन्तः सन्ति, भवतां दर्शनं प्राप्तम् इति एकं, द्वितीयं तत्र एकं सेल्फ् इण्ट्रेस्ट् अस्ति एव, अहं तु सम्पादकः अस्मि पत्रिकायाः, पत्रिकासम्पादकस्य सन्तोषः कदा भवति, कदाचित् प्रशंसादिनिमित्तद्वारा सन्तोषः, मम तु तादृश सन्तोषः न भवति, तथा भवता माम् इन्द्रः चन्द्रः बृहस्पति इति वदन्तु, मम सन्तोषः न भवति, मम सन्तोषः कुत्र भवति, यदि हा ग्राहकः, इदानीं 50,000 अस्ति, अग्रिमवर्षे 16,000 प्रिण्ट् आर्डर् भवति वा, तर्हि मम सन्तोषः भवति, तदनन्तरमासे 17,000 इति प्रिण्ट् आर्डर् भवति वा, तर्हि मम सन्तोषः भवति, अन्या सन्तोषः भवतु न भवति। अतः इदानीं वयं सर्वे मिलित्वा सन्देशस्य एकः गणः अस्ति किल, तस्य गणस्य सन्तोषं वर्धयितुं शक्नुमः वा इति चर्चा करणीया इति अहं वदामि, मुख्य उद्देशः मम सः। परम् एतस्याः पत्रिकायाः ग्राहकता वर्धनीया, संस्कृतक्षेत्रे प्रायः 60+ सन्ति अद्य सन्ति, कश्चन मासपत्रिकाः सन्ति, साप्ताहिक्यः सन्ति, दिनपत्रिकाः सन्ति, विभिन्नपत्रिकाः सन्ति, दिनपत्रिका नाम नानादिनपत्रिका प्रतिदिनं न प्रकाश्यते, सप्ताहे द्विवारं कदाचित् एकवारम् एवं प्रकाश्यते, किञ्चित् दिनपत्रिका अस्ति, काश्चन दिनपत्रिकाः इण्टर्नेट् द्वारा वेब् मध्ये उपलभ्यन्ते, एवञ्च विभिन्नपत्रिकाः सन्ति, तासु सर्वासु पत्रिकासु दिनेश् इति पत्रिका का स्यात् इत्युक्ते सम्भाषणसन्देशे तत्र प्रश्नः नास्ति, परम् एतादृशगुणस्तरयुक्ता अन्या कापि पत्रिका नास्ति। अन्यासां सर्वासामपि पत्रिकाणां ग्राहकाः कति भवन्ति, 1,000 भवति महासङ्ख्या इति अर्थः। अत्र केभ्यश्चित् वर्षेभ्यः पूर्वं प्रायः पञ्चाशत् वर्षेभ्यः पूर्वम् अत्र एका पत्रिकाविषये गोष्ठी आसीत्, डेमोक्रेसी सेमिनार् आसीत्, तत्र एकस्य भाषणमासीत्, सुधर्म इति पत्रिका, तस्याः सम्पादकः तदा जीवति स्म, वरदराजयङ्गा इति, सः यदा जीवति तस्मिन् कालस्य इदं, तदानीं तस्याः अत्यधिकग्राहकसङ्ख्या अस्माकं सुधर्मापत्रिकायाः आसीत् इति सुधर्मप्रतिनिधिः अवदत्। तस्याः का सङ्ख्या आसीत् इत्युक्ते 1,500 जनाः ग्राहकाः आसन् तस्य, सा सर्वासां पत्रिकाणां ग्राहकसङ्ख्यायाम् अत्यधिकसङ्ख्या आसन्, अन्यासां का सङ्ख्या इति वयं कर्तुं शक्नुमः। एवं सन्देशस्य ग्राहकसङ्ख्या, एवं तन्मते
शतमानेन गणयन्तः एकशतं द्विशतं त्रिशतं इति गणयन्ति वयं तु सहस्रमानेन एकं जीरो योजयित्वा इति गणयितुम् इच्छामः अतः अस्माकम् एकसहस्रं द्विसहस्रं त्रिसहस्रं पञ्चसहस्रं दशसहस्रं पञ्चदशसहस्रम् इति एवं गणयितुम् इच्छामः अतः अस्माकं वर्धनमपि एकं द्वयं त्रयम् इति न अथवा दश विंशति इति न अस्माकं तु शतं सहस्रम् इति एकेन वारेण वर्धनीयम् इति अपेक्षा विद्यमानपत्रिकाणां किं पश्यामः सन्देशस्य स्थितिः बहु उत्तमा किन्तु एतावता वयं न सन्तुष्टाः सन्तुष्टा नाम असन्तोषः केषुचित् विषयेषु भवेत् तत्र संस्कृते बह्व्यः सूक्तयः भवन्ति असन्तुष्टः द्विजः नष्टः सन्तुष्टश्च महीपतिः तन्नाम ये उत्तमजीवनं कुर्वन्ति ते धनादि विषयेषु असन्तुष्टा न भवेत् यावत् भगवता दत्तं तावत् प्राप्त सन्तोषेण भवेत् इति तेषां जीवनं किन्तु राजा इत्यादि ये भवन्ति ते ये सन्तुष्टाः भवन्ति राज्यविस्तारः भवति एवञ्च ग्राहकसङ्ख्या विषयेपि अस्माकम् असन्तुष्टिः भूषणमेव दूषणं न धनादिविषये असन्तुष्टिः दूषाय किन्तु ग्राहकसङ्ख्या विषये असन्तुष्टिः भूषणमेव तस्मात् वयम् असन्तुष्टाः स्मः इदानीं सन्देशस्य असमर्थ्य पञ्चदशसहस्रं ग्राहकाः सन्ति एषा सङ्ख्या अन्यथा न वक्तव्या अस्माकम् अर्थं पृच्छन्ति कति ग्राहकाः सन्ति इति वयं वदामः एकलक्षं लीडर्शिप् अस्ति इति वदामः वाचकाः कति सन्ति इति ग्राहकाः कति सन्ति हा एकलक्षं वाचकाः सन्ति इति ते यत्किमपि पृच्छन्तु अस्माकम् उत्तरं किम् अस्माकं लीडर्शिप् इत्येव को कापि पत्रिका कोऽपि पत्रिकाजनः वाचकग्राहकसङ्ख्यां न वदति भवन्तः सर्वासु पत्रिकासु पठन्ति चेत् अद्य अहं विजयकर्नाटक इति पत्रिका अस्ति तत्र मुखपुटे एव इदमस्ति वयं नम्बर् वन् स्मः इति तर्हि भवतां ग्राहकाः कुत्र सन्ति तद् न वदन्ति ते अस्माकं लीडर्शिप् एतावदस्ति इति वदन्ति पत्रिकाधर्मः अस्ति यथा महिलाः स्वकीयं वयः न वदन्ति पुरुषाः स्वकीयम् आयः न वदन्ति तत्तदेव पत्रिकाजनाः ग्राहकसङ्ख्यां न वदन्ति अतः बहिः कति सङ्ख्या का संख्या अस्ति एकलक्षाधिकवाचकाः सन्ति इत्येव वक्तव्यं किन्तु इदानीं के ग्राहकाः सन्ति पञ्चदशसहस्र सहित अस्मान् ग्राहकाः सन्ति एतावता वयं न सन्तुष्टाः एतस्याः पत्रिकायाः आरम्भसमये अहमेव सम्पादकः आसम् मध्ये कानिचन वर्षाणि विश्वासमहोदयः सप्तवर्षाणि विश्वासमहोदयः सम्पादकः आसीत् आरम्भे वर्षद्वयं सम्पादकः आसम् अनन्तरं कार्यार्थं कृतवन्तः तत् कार्यं कुर्वन् आसन् तस्मिन् काले द्वित्राः अंशाः मनसि स्थापिताः आसन् एकः अंशः कम्पेरिटिव्लि वदामि यथा युतकं किमपि क्रेतव्यं कीदृशं क्रेतुम् इच्छामः वयं काटन् वा टेलिकाट् वा भिन्नभिन्न तानि नामानि अहं न जानामि किन्तु बहूनि सन्ति कीदृशं वयं क्रेतुम् इच्छामः यस्य एवम् इस्त्री इत्यादि भवति तादृशं यस्य प्रतिदिनम् इस्त्री करणीयं कृत्वा अस्ति तत् कोऽपि न इच्छति राजगृहीति जनाः इच्छन्ति एवं जनाः कीदृशं वस्त्रं क्रेतुम् इच्छन्ति यस्य पुनः पुनः इस्त्री न भवेत् तादृशम् आनुकूल्ये उक्तम् इति इच्छन्ति तथा यदि कश्चित् जनः पत्रिकां क्रेतुम् इच्छति कां पत्रिकां का पत्रिका क्रेतव्यं सः इच्छेत् अस्माकं पत्रिका सम्भाषणसन्देशः तर्हि एतत् नाम नास्ति किन्तु एषा या पत्रिका आरप्स्यते सा पत्रिका क्रीतव्यम् एकैकोपि इच्छेत् इति अस्माकं स्थितिः अस्ति स्वप्नः तस्मिन् समये इदानीं सा स्थितिः आगता इति वक्तुं शक्नुमः यदि कापि पत्रिका क्रीतव्या का पत्रिका हा सम्भाषणसन्देशः भो इति बहवः वदन्ति सा स्थितिः किञ्चिदेव प्राप्ता इति वक्तुं शक्नुमः इति एकः सूत्रः द्वितीयः सूत्रः अस्माकम् आसीत् एतस्याः ग्राहकाः पञ्चविंशतिसहस्रं भवेयुः द्वितीयसूत्रापेक्षा तदा अस्माकं व्यवस्थापकाः उक्तवन्तः यदि पञ्चविंशतिसहस्रं ग्राहकाः भविष्यन्ति तर्हि वयम् एतां पत्रिकां वीक् इव करिष्यामः वीक् इण्डिया टुडे इत्यादि पत्रिकाः एताः भवन्ति उत्तमकागदयुक्तं बहु श्वेतकागदयुक्तं बहुवर्णात्मकं यद्भवति तादृशं करिष्यामः किन्तु कण्डिशन् पञ्चविंशतिसहस्रं ग्राहकाः भवेयुः इदानीम् अस्माकं पत्रिका फोर् कलर् अस्ति अन्यासु पत्रिकासु इदं स्थितिः उत्तमा अस्ति अस्माकं स्थितिः अत्युत्तमा अस्ति तथापि पूर्वं ते आश्वासनं कृतवन्तः फोर् कलर् वीक् सदृशी पत्रिका काचित् करिष्यते इति
सा संख्या प्राप्त मैं कि मम तो इच्छा अंत वृद्धा अभव षष्टिवर्षीय अस्प्यपि केशा न श्वेता गता वृद्धा जाता इतर बहूं वर्षा हम न जीवे मरणा पूर्व एकताभ्याम नेत्राभ्याम पंचविश सहस्र ग्राहका द्रष्टव्य मैं संकल्प अस्त अतः वयं सर्वे वयं न शक्नुमः अस्माकं पुत्रा करिष्यन्ति अस्माकं पौत्रा करिष्यन्ति इति वक्तुं भवतां इदं नास्ति मम अपेक्षा का अस्ति वयं सर्वे अहमपि प्रयासं करिष्यामि वयं सर्वे मिलित्वा तावेका रेखा तदेक सुवर्णरेखा इति वक्तुं शक्नुमः सा रेखा अतिक्रान्तव्या सर्वत्र कश्चित् अपि गन्तुम् अर्हति इति अस्ति तर्हि तामति रेखाम् अतिक्रान्तुं प्रयासः करोमि तदर्थं भवतां सर्वेषां सहकारम् अपेक्षामि तन्नाम पंचविंश सहस्रं ग्राहकाः असफलीकरणीयाः वयं सर्वे प्रयासं करिष्यामः तां रेखाम् अतिक्रम्य गन्तव्यं तदपि संस्कृतभाषा रोदिति इति जनानाम् इदमस्ति न संस्कृतभाषा समृद्धा भाषा आत्मविश्वासयुक्ता भाषा ओह पश्यतु रे अस्माकं एतावन्तः ग्राहकाः सन्ति वयं दर्शयितुम् इच्छामः समाजस्य कृतः अन्यत्रत्रापि छात्राः सन्ति वेतनं दिनमस्ति सर्वकारः प्रोत्साहनं ददाति इति रोदनम् एव प्रचलति न रोदनं न आत्मविश्वासवचनानि सन्ति यथा यदि ऐ टि मध्ये कश्चन उद्योगी भवति साभिमानं वदति अहं 50,000 60,000 लक्षं रूप्यकाणि वेतनं प्राप्नोमि इति साभिमानं वदति व्यवहारः अभिमानयुक्तः तथा संस्कृतक्षेत्रे अभिमानः वर्धयेत् तस्मात् पत्रिकां वयं वर्धयितुम् इच्छामः एक पत्रिका द्वारा भी अभिमान वर्धन इच्छा तदर्थम वे किं कर्तुं शक्नुयात् वयं सर्वे ग्राहकाः सर्वे स्यामेव अतः के ग्राहकाः न सन्ति सन्ति इति न पृच्छामि यदि ग्राहकाः सन्ति तत्र धनं दत्वा शीघ्रं ग्राहकाः भवन्तु अतः प्रत्येकस्य घण्टे वयं सर्वे ग्राहकाः स्मः इति चिन्तयामः तर्हि एतेन पत्रिकायाः कार्यम् अभवत् वा न ग्राहकाः सङ्ग्रहणीयाः कति सङ्ग्रहणीयाः तमेकं पृच्छामि सः यदि शुल्कं ददाति चेत् अहम् अन्य ददामि इति एवं चेत् पञ्चविंशसहस्रं कदा इह जन्मनि अहं द्रष्टुं शक्नोमि यदि सा संख्या प्राप्तव्या तर्हि किं करणीयं शतशः जनाः एवम् अधिकसङ्ख्यया ग्राहकान् सङ्ग्रहणीयं तत् वयं सर्वे विभिन्नेषु उद्योगेषु स्मः अस्माकं क्षेत्रमपि वयं सर्वे संस्कृताध्यापकान् अतः संस्कृतज्ञाः बहवः अस्माकं सुहृदस्सन्ति अतः वयं शतं ग्राहकान् कर्तुं शक्नुयामः इति न स्यात् तथापि अत्र उपस्थितः एकः कोऽपि अतिन्यूनसङ्ख्या नाम 2 digits कर्तुं शक्नुयामः वा 2 digits वयं तथा दश 2 digits तत्र मिनिमम् दश एव नवनवतिपर्यन्तमपि 2 digits अनन्तरं 3 आगच्छति अतः अत्यल्पं 1 digit नाङ्गीक्रियते अतः नवपर्यन्तम् अङ्गीकारः अतः 2 digit संख्या स्वीकरणीया दशग्राहकाः सङ्ग्रहणीया शक्यते वा अत्र द्वित्रान् मार्गान् अहं दर्शयामि कथं शक्यते इति अत्र वार्षिकं ग्राहकशुल्कं दशाधिकशतं वयं तु पत्रिकायां विकासम् इच्छामः ग्राहकसङ्ख्या करणीया अनन्तरं ते अग्रिमवर्षे ते परित्यक्ष्यन्ति तस्मात् किं करणीयं वर्षत्रयस्यैव ग्राहकसङ्ख्यासङ्ग्रहणं ग्राहकशुल्कं सङ्ग्रहणं 300 रूप्यकाणि वर्षत्रयस्यैव सङ्ग्रहणीयं 300 रूप्यकाणि सङ्ग्रहीतुं प्रयासः करोमि एकवर्षस्य न यदि प्रतिवर्षं फलं कर्तुं न शक्नुमः अतः एकवारं गच्छामः 300 ददातु इति उक्त्वा सङ्ग्रहणीयम् अतः 300 वर्षत्रयस्य ग्राहकत्वं स्वीकरणीयम् इति प्रथमं द्वितीयं दशजनाः अन्वेष्टव्याः एते कुत्र सन्ति यदि अस्मात् परिचिताः सन्ति संस्कृते सम्भाषणं कुर्वन्तः सन्ति ते सर्वे ग्राहकाः भवितुमर्हन्ति यदि ते न सन्ति तर्हि किं करणीयं यदि भवत्य तादृशाः सन्ति वा दशजनाः सन्ति वा एषा खिन्ना भवेत् इति सन्ति तर्हि तस्य टार्गेट् 3 digits भवत्य सन्ति वा दशजनाः ओ तर्हि मया अण्डर् एस्टिमेट् कृतं क्षन्तव्याः
भवन्ति संस्कृत अभिमानः अस्माकं देशे सर्वत्र अस्ति वयमिच्छामः वा